अग्ने त्वमारयाम्यो अस्मान् स्वस्ति वदति दुर्गाणि विश्वाः कोष्ठरुद्रे भवान् उर्वे भवा लोकाय तनयाय शय्योः विश्वारिणो दुःखः राजमेधस्य ब्रह्मनावादुभिदादिपशिः अग्ने अत्रिमन्मनसा गृह्णानो अस्माकम् भोध्यविदा तमूनाम् कृतनादिधकम् सहमानमुक्तमग्निम् भवेम परमात् सदस्तात् स नः परिषदति दुर्गा विश्वाक्षामद्देवो अधिदुरिताद्यग्निः रत्नोऽषि कमीक्ष्यो हद्धरेषु सनाचोदानव्यसत्सि स्वान्ताग्ने तनुम् बिभ्रय स्वास्मभ्यम् तसौभगमायजस्व गोभिर्जिष्णवैषोरिषिन्द्रवेन्द्रविष्णोरनुसञ्चरेम नागस्य पुष्पमपि सम्प्रदानो वैष्णवीम् लोकहिमालीन्द्राम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। Thank you.